अर्जुन उवाच। अर्जुन उवाच। कच्चिन्नो भयविभ्रष्टः। कच्चिन्नो भयविभ्रष्टः। छिन्नाभ्रमिव नश्यति। छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो। अप्रतिष्ठो महाबाहो। विमूढो ब्रह्मणः पथि। विमूढो ब्रह्मणः पथि। कच्चिन्नो भयविभ्रष्टश्छिन्नाभ्रमिव नश्यति। कच्चिन्नो भयविभ्रष्टश्छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। कच्चिन्नो भयविभ्रष्टश्छिन्नाभ्रमिव पश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। कश्चिन्नो भयविभ्रष्टश्छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। एतन्मे संशयं कृष्ण। एतन्मे संशयं कृष्ण। छेत्तुमर्हस्य शेषतः। छेत्तुमर्हस्य शेषतः। त्वदन्यः संशयस्यास्य। त्वदन्यः संशयस्यास्य। छेत्ता न ह्युपपद्यते। छेत्ता न ह्युपपद्यते। एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः। एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः। त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते। त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते। श्रीभगवानुवाच। श्रीभगवानुवाच। पार्थ नैवेह नामुक्त। पार्थ नैवेह नामुक्त। विनाशस्तस्य विद्यते। विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित्। न हि कल्याणकृत् कश्चित्। दुर्गतिं तात गच्छति। दुर्गतिं तात गच्छति। पार्थ नैवेह नामुक्त विनाशस्तस्य विद्यते। पार्थ नैवेह नामुक्त विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। पार्थ नैवेह नामुक्त विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। पार्थ नैवेह नामुक्त विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतान् लोकान्। प्राप्य पुण्यकृतान् लोकान्। उषित्वा शाश्वतीः समाः। उषित्वा शाश्वतीः समाः। शुचीनां श्रीमतां गेहे। शुचीनां श्रीमतां गेहे। योगभ्रष्टोऽभिजायते। योगभ्रष्टोऽभिजायते। प्राप्य पुण्यकृतान् लोकानुषित्वा शाश्वती समाः। प्राप्य पुण्यकृतान् लोकानुषित्वा शाश्वतीः समाः। शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते। शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते। प्राप्य पुण्यकृता लोकानुषित्वा शाश्वती समाः। शुचीनां श्रीमताङ्गेः योगभ्रष्टोऽभिजायते। प्राप्य पुण्यकृता लोकानुषित्वा शाश्वती समाः। शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते। अथवा योगिनामेव। अथवा योगिनामेव। कुले भवति धीमताम्। कुले भवति धीमताम्। एतद्धि दुर्लभतरम्। एतद्धि दुर्लभतरम्। लोके जन्म यदीदृशम्। लोके जन्म यदीदृशम्। अथवा योगिनामेव कुले भवति धीमताम्। अथवा योगिनामेव कुले भवति धीमताम्। एतद्धि दुर्लभतरल्लोके जन्म यदीदृशम्। एतद्धि दुर्लभतरल्लोके जन्म यदीदृशम्। अथवा योगिनामेव कुले भवति धीमताम्। एतद्धि दुर्लभतरल्लोके जन्म यदीदृशम्। अथवा योगिनामेव कुले भवति धीमताम्। एतद्धि दुर्लभतरल्लोके जन्म यदीदृशम्। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।